श्रीमद्देवी भागवत महापुराणम् उत्तरार्ध सप्तमस्कन्धः श्री जगन्नम्बायै नमः। अथ प्रथमोऽध्यायः। सूत उवाच श्रुत्वा एतां तापसात् दिव्यां कथां राजा मुदान्वितः व्यासं पप्रच्छ धर्मात्मा परीक्षितः सुतः पुनः। जनमेजय उवाच स्वामिन् सूर्य अन्वयानां च राज्ञां वंशस्य विस्तरं तथा सोम अन्वयानां च श्रोतुकामो अस्मि सर्वथा। कथय अनघ सर्वज्ञ कथां पापप्रणाशिनी चरितं भूपतीनां च विस्तरात् वंशयोः द्वयोः। ते हि सर्वे पराशक्तिभक्ताः इति मया श्रुतं। देवी भक्तस्य चरितं शृण्वन् को अस्ति विरक्तिभाक् इति राजर्षिणा पृष्टः। व्यासः सत्यवतीसुतः तम् उवाच मुनिश्रेष्ठः प्रसन्नवदनः मुनिः। व्यास उवाच निशामय महाराज विस्तरात् गततो मम सोमसूर्य अन्वयानां च तथा अन्येषां समुद्भवं। विष्णोः नाभिसरोजात् वै ब्रह्मा अभूत् चतुराननः तपस्तप्त्वा सम् आराध्य महादेवीं सुदुर्गमां तया दत्तवरः दाता जगत्कर्तुं समुद्यतः। न अशकन् मानुषीं सृष्टिं कर्तुं लोकपितामहः विचिन्त्य बहुधा चित्ते सृष्ट्यर्थे चतुराननः। न विस्तारं जगाम आशु रचितापि महात्मना ससर्ज मानसान् पुत्रान् सप्त संख्यान् प्रजापतिः मरीचिः अंगिरा अत्रिश्च वसिष्ठः पुलः क्रतुः पुलस्त्यश्च इति विख्याताः सप्त एते मानसासुताः। रुद्रः रोषात् समुत्पन्नः अपि उत्सङ्गात् नारदः अभवत्। दक्षः अङ्गुष्ठात् तथा अन्येऽपि मानसाः सनकादयः। वामाङ्गुष्ठात् दक्षपत्नी जाता सर्वाङ्गसुन्दरी वीरिणी नाम विख्याता पुराणेषु महीपते। असिक्नी इति च नाम्ना सा यस्यां जातः अथ नारदः देवर्षिप्रवरः कामं ब्रह्मणः मानसः सुतः। जनमेजय उवाच अत्र मे संशयो ब्रह्मन् यदुक्तं भवता वचः। वीरिण्यां नारदः जातः दक्षात् इति महातपाः। कथं दक्षस्य पत्न्यां तु वीरिण्यां नारदः मुनिः जातः हि ब्रह्मणः पुत्रः धर्मज्ञः तापसोत्तमः। विचित्रम् इदम् आख्यातं भवता नारदस्य च दक्षात् जन्म अस्य भार्यायां तद्वदस्व स विस्तरं। पूर्वदेहः कथं मुक्तः शापात् कस्य महात्मना नारदेन बहुज्ञेन कस्मात् जन्म कृतं मुने। व्यास उवाच ब्रह्मणा असौ समादिष्टः दक्षः सृष्ट्यर्थम् आदितः। प्रजाः सृज इति सुभृशं वृद्धिहेतोः स्वयंभुवा। ततः 5,000 जनयामास वीर्यवान्। दक्षः प्रजापतिः पुत्रान् वीरिण्यां बलवत्तरान् दृष्ट्वा तान् नारदः पुत्रान् सर्वान् वर्धयिषून्। प्रजाः उवाच प्रहसन् वाचं देवर्षिः कालनोदितः। भुवप्रमाणम् अज्ञात्वा स्रष्टुकामाः प्रजाः कथं लोकानां हास्यतां यूयं गमिष्यत न संशयः। पृथिव्या वै प्रमाणं तु ज्ञात्वा कार्यः समुद्यमः कृतः असौ सिद्धिम् आयाति न अन्यथा इति विनिश्चयः। बालिशाः बत यूयं वै यद् अज्ञात्वा भुवस्थलं समुद्यता प्रजाः कर्तुं कथं सिद्धिः भविष्यति। व्यास उवाच नारदेन एव मुक्ताः ते हर्यश्वाः दैवयोगतः। अन्योन्यम् ऊचुः सहसा सम्यक् आह मुनिः किल ज्ञात्वा प्रमाणम् उर्व्याः तु सुखं श्रक्ष्यामहे प्रजाः इति संचिन्त्य ते सर्वे प्रयाताः प्रेक्षितुं भुवः। तलं सर्वं परिज्ञातुं वचनात् नारदस्य च प्राच्यां केचित् गताः कामं दक्षिणस्यां तथा अपरे प्रतीच्याम् उत्तरस्यां तु कृत उत्साहाः समन्ततः। दक्षः पुत्रान् गतान् दृष्ट्वा प्रीडितस्तु शुचाभृशं
अन्यान् उत्पादयामास प्रजार्थं कृतनिश्चयः ते अपि तत्र उद्यताः कर्तुं प्रजार्थम् उद्यमं सुताः नारदः प्राक् तान् दृष्ट्वा पूर्वं यद्वचनं मुनिः बालिशाः बत यूयं वै यदज्ञात्वा भुवः किल प्रमाणं तु प्रजाः कर्तुं प्रवृत्ताः केन हेतुना श्रुत्वा वाक्यं मुनेः ते अपि मत्वा सत्यं विमोहिताः जग्मुः सर्वे यथा पूर्वं भ्रातरश्चलिताः तथा तान् सुतान् प्रस्थितान् दृष्ट्वा दक्षः कोपसमन्वितः शशाप नारदं कोपात् पुत्रशोकसमुद्भवात् दक्ष उवाच नाशिता मे सुताः यस्मात् तस्मात् नाशम् अवाप्नुहि पापेन अनेन दुर्बुद्धे गर्भवासं व्रजेति च पुत्रः मे भव कामं त्वं यतः मे भ्रंशिताः सुताः इति शब्दः ततो जातः वीरिण्यां नारदः मुनिः षष्ठिः भूयः असृजत्कन्या वीरिण्याम् इति नः श्रुतं शोकं विहाय पुत्राणां दक्षः परमधर्मवित् तासां त्रयोदश प्रादात् कश्यपाय महात्मने दश धर्माय सोमाय सप्तविंशति भूपते द्वे चैव भृगवे प्रादात् चतस्रः अरिष्टनेमिने द्वे चैव अंगिरसे कन्ये तथा एव अंगिरसे पुनः तासां पुत्राश्च पौत्राश्च देवाश्च दानवाः तथा जाता बलसमायुक्ताः परस्परविरोधकाः रागद्वेष अन्विताः सर्वे परस्परविरोधिनः सर्वे मोहावृताः शूराः हि अभवन् अतिमायिनः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे सोमसूर्यवंशवर्णने दक्षप्रजापतिवर्णनं नाम प्रथमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वितीयोऽध्यायः। जनमेजय उवाच मम आख्याहि महाभाग राज्ञां वंशं सुविस्तरं सूर्य अन्वयप्रसूतानां धर्मज्ञानां विशेषतः। व्यास उवाच शृणु भारत वक्ष्यामि रविवंशस्य विस्तरं यथा श्रुतं मया पूर्वं नारदात् ऋषिसत्तमात् एकदा नारदः श्रीमान् सरस्वत्याः तटे शुभे आजगाम आश्रमे पुण्ये विचरन् स्वेच्छया मुनिः प्रणम्य शिरसा पादौ तस्य अग्रे संस्थितः ततः तस्य आसनं दत्वा कृत्वा अर्पणम् अथ आदरात् विधिवत् पूजयित्वा तम् उक्तवान् वचनं तु इदं पावितो अहं मुनिश्रेष्ठ पूज्यस्य आगमनेन वै कथां कथया सर्वज्ञ राज्ञां चरितसंयुतां राजानः ये समाख्याताः सप्तमे अस्मिन् मनोः कुले तेषाम् उत्पत्तिः अतुला चरितं परम अद्भुतं श्रोतुकामो अस्मि अहं ब्रह्मन् सूर्यवंशस्य विस्तरं समाख्याहि मुनिश्रेष्ठ समास व्यासपूर्वकम् इति पृष्टः मया राजन् नारदः परमार्थवित् उवाच प्रहसन् प्रीतः सम् आभाष्य मुदान्वयं नारद उवाच शृणु सत्यवती सूनो राज्ञां वंशम् अनुत्तमं पावनं कर्णसुखदं धर्मज्ञानादिभिः युतं ब्रह्मा पूर्वं स जगत्कर्ता नाभिपङ्कजसम्भवः विष्णोः इति पुराणेषु प्रसिद्धः परिकीर्तितः सर्वज्ञः सर्वकर्ता असौ स्वयंभूः सर्वशक्तिमान् तपस्तत्त्वा स विश्वात्मा वर्षाणाम् अयुतं पुरा सृष्टिकामः शिवां ध्यात्वा प्राप्य शक्तिम् अनुत्तमां पुत्रान् उत्पादयामास मानसान् शुभलक्षणान् मरीचिः प्रतितः तेषां भवत् सृष्टिकर्मणि तस्य पुत्रः अतिविख्यातः कश्यपः सर्वसम्मतः त्रयोदश एव तस्य आसन् भार्याः दक्षसुताः किल देवाः सर्वे समुत्पन्नाः दैत्याः यक्षाश्च पन्नगाः पशवः पक्षिणश्चैव तस्मात् सृष्टिः तु काश्यपी देवानां प्रतितः सूर्यः विवस्वान् नाम तस्य तु तस्य पुत्रः स विख्यातः वैवस्वतमनुः नृपः तस्य पुत्रः तथा इक्ष्वाकुः सूर्यवंशविवर्धनः नव अभवन् सुताः तस्य मनोः इक्ष्वाकुपूर्वजाः
तेषां नामानि राजेन्द्र शृणुष्व एकमनाः पुनः इक्ष्वाकुः अथ नाभागः दृष्टः शर्यातिरेव च नरिष्यन्तः तथा प्रांशुः नृगः दिष्टश्च सप्तमः करुषश्च पृषद्रश्च नव एते मानवाः स्मृताः इक्ष्वाकुः तु मनोः पुत्रः प्रथमः समजायत तस्य पुत्रशतं च आसीत् ज्येष्ठः विकुक्षिः आत्मवान् नवानावंशविस्तारं संक्षेपेण निशामय शूराणामनुपुत्राणां मनोः अन्तर्जन्मनां नाभागस्य तु पुत्रः अभूत् अम्बरीषः प्रतापवान् धर्मज्ञः सत्यसन्धश्च प्रजापालनतत्परः दृष्टात् तु दार्ष्टकं छत्रं ब्रह्मभूतम् अजायत सङ्ग्रामकातरं सम्यक् ब्रह्मकर्मरतं तथा शर्यातेः तनयश्च अभूत् आनर्तः नाम विश्रुतः सुकन्या च तथा पुत्री रूपलावण्यसंयुता च्यवनाय सुता दत्ता राज्ञा अपि अन्दाय सुन्दरी मुनिसुलोचनः जातः तस्याः शीलगुणेन विहितः रविपुत्राभ्याम् अश्विभ्याम् इति नः श्रुतम् जनमेजय उवाच सन्देहो अयं महान् ब्रह्मन् कथायां कथितः त्वया यद् राज्ञा मुनये अन्दाय दत्ता पुत्री सुलोचना कुरूपा गुणहीना वा नारी लक्षणवर्जिता पुत्री यदा भवेत् राजा तदा अन्दाय प्रयच्छति ज्ञात्वा अन्धं सुमुखीं कस्मात् दत्तवान् नृपसत्तमः कारणं ब्रूहि मे ब्रह्मन् अनुग्राह्यः अस्मि सर्वदा सूत उवाच इति राज्ञः वचः श्रुत्वा परीक्षितः सुतस्य वै द्वैपायनः प्रसन्नात्मा तम् उवाच हसन्निव व्यास उवाच वैवस्वतसुतः श्रीमान् शर्यातिर्नाम पार्थिवः तस्य स्त्रीणां सहस्राणि चत्वारि आसन् परिग्रहाः राजपुत्र्यः स्वरूपाश्च सर्वलक्षणसंयुताः पत्न्यः प्रेमयुताः सर्वाः प्रिया राज्ञः सुसम्मताः एका पुत्री तु तासां वै सुकन्या नाम सुन्दरी पितुः प्रिया च मातॄणां सर्वासां चारुहासिनी नगरात् न अतिदूरे अभूत् सरः मानससन्निभं बद्धसोपानमार्गं च स्वच्छपानीयपूरितं हंसकारण्डवाकीर्णं चक्रवाक उपशोभितं दात्यूहसारसाकीर्णं सर्वपक्षिगणावृतं पञ्चदा कमलोपेतं चञ्चरीक सुसेवितं पार्श्वतश्च द्रुमाकीर्णं वेष्टितं पादपैः शुभैः सालैः तमालैः सरलैः पुन्नाग अशोकमण्डितं वट अश्वत्थ कदम्बैश्च कदलीकण्डराजितं जम्बीरैः बीजपूरैश्च खर्जूरैः पनसैः तथा क्रमुकैः नारिकेलैश्च केतकैः काञ्चनद्रुमैः द्यूतिकाजालकैः शुभ्रैः संवृतं मल्लिकागणैः जम्बू आम्र तिन्त्रिणीभिश्च करञ्ज कुटज आवृतं पलाशनिम्ब कदिर बिल्व आमलक मण्डितं बभूव कोकिला रावः केकास्वन विराजितं तत्समीपे शुभे देशे पादपानां गणावृते भार्गवश्चवनः शान्तः तापसः संस्थितः मुनिः ज्ञात्वा असौ विजनं स्थानं तपस्तेपे समाहितः कृत्वा दृढ आसनं मौनम् आदाय जितमारुतः इन्द्रियाणि च संयम्य त्यक्त आहारः तपोनिधिः जलपानादिरहितः ध्यायन् आस्ते पराम्बिकां स वल्मीकः अभवत् राजन् लताभिः परिवेष्टितः कालेन महता राजन् समाकीर्णः पिपीलिकैः तथा स संवृतः धीमान् मृत्पिण्ड इव सर्वतः कदाचित् स महीपालः कामिनी गणसंवृतः आजगाम सरः राजन् विहर्तुम् इदम् उत्तमं शर्यातिः सुन्दरी वृन्द संयुतः सलिले अमले क्रीडासक्तः महीपालः बभूव कमलाकरे सुकन्यावनमासाद्य विजहार सखीवृता सुमनांसि विचिन्वन्ति
चञ्चला चञ्चलोपमा सर्वाभरणसंयुक्ता रणच्चरणनूपुरा चङ्क्रममाणा वल्मीकं च्यवनस्य समासदत् क्रीडासक्तः उपविष्टा सा वल्मीकस्य समीपतः ददर्श च अस्य रन्ध्रे वै खद्योत इव ज्योतिषी किम् एतत् इति सञ्चिन्त्य सम् उद्धर्तुं मनोददे गृहीत्वा कण्टकं तीक्ष्णं त्वरमाणा कृशोदरी सा दृष्टा मुनिना बाला समीपस्था कृत उद्यमा विचरन्ती सुखे शान्ता मन्मथस्य इव कामिनी तां वीक्ष्य सुदतीं तत्र क्षामकण्ठः तपोनिधिः तामभाषत कल्याणी किम् एतत् इति भार्गवः दूरं गच्छ विशालाक्षी तापसो अहम्बरानने मा बिन्दस्व अद्य वल्मीकं कण्टकेन कृशोदरी तेन इदं प्रोच्यमानापि सा च अस्य न शृणोति वै किमु खलु इदम् इत्युक्त्वा निर्बिभेद अस्य लोचने दैवेन नोदिता भित्त्वा जगाम नृपकन्यका क्रीडन्ती शङ्कमाना सा किं कृतं तो मया इति च चुक्रोध सः तदा विद्धनेत्रः परममन्युमान् वेदना अभ्यर्थितः कामं परितापं जगामः शकृत्मूत्रनिरोधः अभूत् सैनिकानां तु तत्क्षणात् विशेषेण तु भूपस्य स अमात्यस्य समन्ततः गज उष्टतुरगाणां च सर्वेषां प्राणिनां तदा ततो रुद्धे शकृत्मूत्रे शर्यातिः दुःखितो अभवत् सैनिकैः कथितं तस्मै शकृत्मूत्रनिरोधनं चिन्तयामास भूपालः कारणं दुःखसम्भवे विचिन्त्य आह ततो राजा सैनिकान् स्वजनान् तथा गृहमागत्य चिन्तार्थः केन इदं दुष्कृतं कृतं सरसः पश्चिमे भागे वनमध्ये महातपाः च्यवनः तापसः तत्र तपश्चरति दुश्चरं केनापि अपकृतं तत्र तापसे अग्निसमप्रभे तस्मात् पीडा समुत्पन्ना सर्वेषाम् इति निश्चयः तपोवृद्धस्य वृद्धस्य वरिष्ठस्य विशेषतः केनापि अपकृतं मन्ये भार्गवस्य महात्मनः ज्ञातं वा यदि वा अज्ञातं तस्य इदं फलम् उत्तमं कैश्च दुष्टैः कृतं स तस्य खेलनं तापसस्य इति पृष्टाः तम् ऊचुः ते सैनिकाः वेदनार्दिताः मनोवाक्कायजनितं न विद्मः अपकृतं वयम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे शर्यातिराजवर्णनं नाम द्वितीयोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ तृतीयोऽध्यायः। व्यास उवाच इति पप्रच्छतान् सर्वान् राजा चिन्ताकुलः तथा पर्यपृच्छत् सुहृद्वर्गं साम्ना च उग्रतयापि च पीड्यमानं जनं वीक्ष्य पितरं दुःखितं तथा विचिन्त्य शूलभेदं सा सुकन्या च इदमब्रवीत् वने मया पितः तत्र वल्मीकः वीरुदावृतः क्रीडन्त्या सुदृढः दृष्टः छिद्रद्वयसमन्वितः तत्र कद्योतवत् दीप्त ज्योतिषी वीक्षते मया सूच्या विद्ये महाराज पुनः कद्योतशङ्कया जलक्लिन्ना तदा सूची मया दृष्टा पितः किल हा हा इति च श्रुतः शब्दः मन्दः वल्मीकमद्यतः तदा अहं विस्मिता राजन् किम् एतत् इति शङ्कया न जाने किं मया विद्धं तस्मिन् वल्मीकमण्डले राजा श्रुत्वा तु शर्यातिः सुकन्या वचनं मृदो मुनेः तद् हेळनं ज्ञात्वा वल्मीकं क्षिप्रम् अभ्यगात् तत्र अपश्यत् तपोवृद्धं च्यवनं दुःखितं वृषं स्फोटयामास वल्मीकं मुनिदेहावृतं वृषं प्रणम्य दण्डवद्भूमौ राजा तं भार्गवं प्रति तुष्टाव विनय उपेतः तम् उवाच कृत अञ्जलिः पुत्र्या मम महाभाग क्रीडन्त्या दुष्कृतं कृतम् अज्ञानात् बालया ब्रह्मन् कृतं तच्छन्तुमर्हसि अक्रोधना हि मुनयः भवन्ति इति मया श्रुतं तस्मात् त्वमपि बालायाः क्षन्तुमर्हसि साम्प्रतं। व्यास उवाच इति श्रुत्वा वचस्तस्य च्यवनः वाक्यमब्रवीत् विनया उपनतं दृष्ट्वा राजानं दुःखितं वृषं राजन् न अहं कदाचित् त्वयि करोमि क्रोधम् अणुवपि न मया अद्य एव शप्तः त्वं दुहित्रा पीडने कृते नेत्रे पीडा समुत्पन्ना मम च अद्य निरागसः तेन पापेन
जानामि दुःखितः त्वं महीपते अपराधं परं कृत्वा देवी भक्तस्य कोजरः सुखं लभेत यदपि भवेत् त्राता शिवः स्वयं किं करोमि महीपाल नेत्रहीनः जरावृतः अन्धस्य परिचर्यां च कः करिष्यति पार्थिव राजोवाच सेवका बहवः सेवां करिष्यन्ति तव अनिशं क्षमस्व मुनिशार्दूल स्वल्पक्रोधा हि तापसाः च्यवन उवाच अन्धो अहं निर्जनः राजन् तपस्तप्तुं कथं क्षमः त्वदीयाः सेवकाः किं ते करिष्यन्ति मम प्रियं क्षमापयसि चेत् मां त्वं कुरु मे वचनं नृप देहि मे परिचर्यार्थं कन्यां कमललोचनां तुष्ये अनया महाराज पुत्र्या तव महामते करिष्यामि तपश्च अहं सा मे सेवां करिष्यति एवं कृते सुखं मे स्यात् तव चैव भविष्यति सन्तुष्टे मयि राजेन्द्र सैनिकानां न संशयः विचिन्त्य मनसा भूप कन्यादानं समाचर न च अत्र दूषणं किञ्चित् तापसो अहं यतव्रतः व्यास उवाच शर्यातिः वचनं श्रुत्वा मुनेः चिन्तातुरोऽभवत् न दास्ये अपि अथवा दास्ये किञ्चित् न उवाच भारत कथम् अन्धाय वृद्धाय कुरूपाय सुतामिमां देवकन्या उपमां दत्त्वा सुखी स्याम् आत्मसंभवां को वा आत्मनः सुखार्ताय पुत्रयाः संसारजं सुखं हरते अल्पमतिः पापः जानन् अपि शुभ अशुभं प्राप्य साध्यवनं भ्रुभ्रूः पञ्चबाणाशर अर्दिता अन्धं वृद्धं पतिं प्राप्य कथं कालं नयिष्यति यौवने दुर्जयः कामः विशेषेण सुरूपया आत्मतुल्यं पतिं प्राप्य किमु वृद्धं विलोचनं गौतमं तापसं प्राप्य रूपयौवनसंयुता अहल्या वासवेन आशु वञ्चिता वरवर्णिनी शक्ता च पतिना पश्चात् ज्ञात्वा धर्मविपर्ययं तस्मात् भवतु मे दुःखं न ददामि सुकन्यकाम् इति संचिन्त्य शर्यातिः विमनाः स्वगृहं ययौ सचिवांश्च समादाय मन्त्रं चक्रे अधिदुःखितः भो मन्त्रिणः ब्रुवन्तु अद्य किं कर्तव्यं मया अधुना पुत्री देया अथ विप्राय भोक्तव्यं दुःखमेव वा विचारयद्वं मिलिताः हितं स्यात् मम मैकतं मन्त्रिण ऊचुः किं ब्रूमः अस्मिन् महाराज संकटे अतिदुरासदे दुर्भगाय सुकन्या येषा कथं देया अतिसुन्दरी व्यास उवाच तदा चिन्ताकुलं वीक्ष्य पितरं मन्त्रिणः तथा सुकन्या तु इङ्गितं ज्ञात्वा प्रहस्य इदमुवाचः पितः कस्मात् भवानद्य चिन्ता व्याकुलित इन्द्रियः मत्कृते दुःखसंविघ्नः विषण्णवदनः असि वै अहं गत्वा मुनिं तत्र सम् आश्वास्य भयार्दितं करिष्यामि प्रसन्नं तम् आत्मदानेन वै पितः इति राजा वचः श्रुत्वा भाषितं यत् सुकन्यया तामुवाच प्रसन्नात्मा सचिवानां च शृण्वतां कथं पुत्री त्वम् अन्धस्य परिचर्यां वने अबलां करिष्यसि जरा आर्तस्य क्रोधनस्य विशेषतः कथम् अन्धाय च अनेन रूपेण रतिसन्निभां ददामि जरया ग्रस्त देहाय सुखवाञ्छया पित्रा पुत्री प्रदातव्या वयोज्ञा अतिबलाय च धनधान्य समृद्धाय न अदनाय कदाचन क्व ते रूपं विशालाक्षि क्व असौ वृद्धः वनेचरः कथं देया मया पुत्री तस्मै न अतिवराय च उटजे नियतं वासः यस्य नित्यं मनोहरे कथम् अम्बुजपत्राक्षि कल्पनीयः मया तव मरणं मे वरं प्राप्तं सैनिकानां तथैव च न ते प्रदानम् अन्धाय रोचते पिकभाषिणी भवितव्यं भवति एव धैर्यं नैव त्यजाम्यहं सुस्थिरा भव शुश्रोणि न दास्ये अन्धाय कर्हिचित् राज्यं तिष्ठतु वा यातु देहो अयं च तथैव मे न त्वां दास्यामि अहं तस्मै नेत्रहीनाय बालिके सुकन्यातं तदा प्राह श्रुत्वा तद्वचनं पितुः प्रसन्नवदना अतीव स्नेहयुक्तम् इदं वचः सुकन्या उवाच न मे चिन्ता पितः कार्या देहि मां मुनये अधुना सुखं भवतु सर्वेषां लोकानां मत्कृतेन हि
सेवयिष्यामि सन्तुष्टा पतिं परमपावनं भक्त्या परमया चापि वृद्धं च विजने वने सती धर्मपरा च अहं चरिष्यामि सुसम्मतं न भोग इच्छा अस्ति मे तात स्वस्थं चित्तं मम अनग व्यास उवाच तच्छ्रुत्वा भाषितं तस्याः मन्त्रिणः विस्मयं गताः राजा च परमप्रीतः जगाम मुनिसन्निधौ गत्वा प्रणम्य शिरसा तम् उवाच तपोधनं स्वामिन् गृहाण पुत्री मे सेवार्थं विधिवत् विभो इत्युक्त्वा असौ ददौ पुत्रीं विवाहविधिना नृपः प्रतिगृह्य मुनिः कन्यां प्रसन्नः भार्गवः अभवत् पारिबर्हं न जग्राह दीयमानं नृपेणः कन्यामेव अग्रहीत् कामं परिचर्यार्थम् आत्मनः प्रसन्ने अस्मिन् मुनौ जातं सैनिकानां सुखं तदा राज्ञश्च परम आह्लादः सञ्जातः तत्क्षणादपि दत्त्वा पुत्रीं यदा राजा गमनाय गृहं प्रति मतिं चकार तन्मङ्गी तदा उवाच नृपं सुता सुकन्या उवाच गृहाण मम वासांसि भूषणानि च मे पितः वल्कलं परिधानाय प्रयच्छ अजिनमुत्तमं वेषं तु मुनिपत्नीनां कृत्वा तपसि सेवनं करिष्यामि तथा तात यथा ते कीर्तिः अच्युता भविष्यति भुवः पृष्ठे तदा स्वर्गे रसातले परलोकसुखाय अहं चरिष्यामि दिवानिशं दत्त्वा अन्धाय च वृद्धाय सुन्दरीं युवतीं तु मां चिन्ता त्वया न कर्तव्या शीलनाशसमुद्भवा अरुन्धती वसिष्ठस्य धर्मपत्नी यथा भुवि तथैव अहं भविष्यामि न अत्र कार्या विचारणा अनसूया यथा साध्वी भार्या अत्रेः प्रतिता भुवि तथा एव अहं भविष्यामि पुत्री कीर्तिकरी तव सुकन्या वचनं श्रुत्वा राजा परमधर्मवित् दत्त्वा अजिनं रुरोध आशु वीक्षतां चारुहासिनीं त्यक्त्वा भूषणवासांसि मुनिवेशधरां सुतां विवर्णवदनः भूत्वा तितः तत्रैव पार्थिवः राज्ञः सर्वाः सुतां दृष्ट्वा वल्कल अजिनधारिणीं रुरुदुः भृशशोकार्ताः वेपमानाः इव अभवन् ताम् आपृच्छ्य महीपालः मन्त्रिभिः परिवारितः ययौ स्वनगरं राजन् मुक्त्वा पुत्रीं शुचार्पिताम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे सुकन्ययोः गार्हस्थ्यवर्णनं नाम तृतीयोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्थोऽध्यायः। व्यास उवाच गते राजनि सा बाला पतिसेवापरायणा बभूव च तथा अग्नीन् सेवने धर्मपरा तत्परा फलानि आधाय स्वाधूनि मूलानि विविधानि च ददौ सा मुनये बाला पतिसेवापरायणा पतिं तप्त उदकेन आशु स्नापयित्वा मृगत्वचा परिवेष्ट्य शुभायां तो भृस्यां स्थापितवती अपि तिलान् यव कुशान् अग्रे परिकल्प्य कमण्डलुं तम् उवाच नित्यकर्म कुरुष्व मुनिसत्तम तम् उत्थाप्य करे कृत्वा समाप्ते नित्यकर्मणि भृस्यां च संस्तरे बाला भर्तारं सन्निवेशयत् पश्चात् आनीय पक्वानि फलानि च नृपात्मजा भोजयामास च्यवनं नीवार अन्नं सुसंस्कृतं भुक्तवन्तं पतिं तृप्तं दत्त्वा आचमनम् आधरात् पश्चात् पूगं पत्राणि ददौ च आदरसंयुतः गृहीतमुखवासं तं संवेश्य च शुभासने गृहीत्वा आज्ञां शरीरस्य चकार साधनं ततः फल आहारं स्वयं कृत्वा पुनर्गत्वा च सन्निधौ प्रोवाच प्रणय उपेता किम् आज्ञापयसे प्रभो पादसंवाहनं ते अद्य करोमि यदि मन्यसे एवं सेवापरा नित्यं बभूव पतितत्परा सायं होम अवसाने सा फलानि आहृत्य सुन्दरी अर्पयामास मुनये स्वादूनि च मृदूनि च ततः शेषाणि बुभुजे प्रेमयुक्ता तद् आज्ञया सुस्पर्श आस्तरणं कृत्वा शाययामास तं मुदा सुप्ते सुखं प्रिये कान्ता पादसंवाहनं तदा चकार पृच्छति धर्मं कुलस्त्रीणां कृशोदरी पादसंवाहनं कृत्वा निशि भक्तिपरायणा निद्रितं च मुनिं ज्ञात्वा सुश्वाप चरण अन्तिके शुचौ प्रतिष्ठितं वीक्ष्य ताळवृन्तेन भामिनी कुर्वाणा शीतलं वायुं शिशेवे स्वपतिं तदा हेमन्ते काष्ठसंभारं कृत्वा अग्निज्वलनं पुरः
स्थापयित्वा तथा अपृच्छत् सुखं ते अस्ति इति च असकृत् ब्राह्मे मुहूर्ते च उत्थाय जलं पात्रं च मृत्तिकां समर्पयित्वा शौचार्थं समुत्थाप्य पतिं प्रिया स्थानात् दूरे च संस्थाप्य दूरं गत्वा स्थिरा अभवत्। कृतशौचं पतिं ज्ञात्वा गत्वा जग्राहतं पुनः आनीय आश्रमम् अव्यग्रा च उपवेश्य आसने शुभे मृत्जलाभ्यां च प्रक्षाल्य पादौ अस्य यथाविधि दत्त्वा आचमनपात्रं तु दन्तधावनम् आहरत्। समर्प्य दन्तकाष्ठं च यथोक्तं नृपनन्दिनी चकार उष्णं जलं शुद्धं सम् आनीतं सुपावनं स्नानार्थं जलमाकृत्य पप्रच्छ प्रणयान्विता। किम् आज्ञापयसे ब्रह्मन् कृतं वै दन्तधावनम् उष्णोदकं सुसम्पन्नं कुरु स्नानं स मन्त्रकं वर्तते होमकालो अयं सन्ध्यापूर्वा प्रवर्तते विधिवत् हवनं कृत्वा देवतापूजनं कुरु। एवं कन्यापतिं लब्ध्वा तपस्विनम् अनिन्दिता नित्यं पर्यचरत्प्रीत्या तपसा नियमेन च अग्नीनाम् अतिथीनां च शुश्रूषां कुर्वती सदा आराधयामास मुदा च्यवनं सा शुभानना। कस्मिंश्चित् अधकाले तु रविजौ अश्विनौ उभौ च्यवनस्य आश्रम अभ्यासे क्रीडमानौ सम् आगतौ। जले स्नात्वा तु तां कन्यां निवृत्तां स्व आश्रमं प्रति गच्छन्तीं चारु सर्वाङ्गीं रविपुत्रौ अपश्यतां। तां दृष्ट्वा देवकन्या आभां गत्वा च अन्तिकम् आदरात् ऊचतुः सम् अभिद्रुत्य नासत्यौ अतिमोहितौ क्षणं तिष्ठवरारोहे प्रष्टुं त्वां गजगामिनी आवां देवसुतौ प्राप्तौ ब्रूहि सत्यं शुचिस्मिते। पुत्री कस्य पतिः कस्ते कथम् उद्यानम् आगता एकाकिनी तडागे अस्मिन् स्नानार्थं चारुलोचने द्वितीया श्रीरिव आभासी कान्त्या कमललोचने इच्छाम् अस्तु वयं ज्ञातुं तत्त्वम् आख्याहि शोभने कोमलौ चरणौ कान्ते स्थितौ भूमौ अनावृतौ हृदये कुरुतः पीडां चलन्तौ चललोचने विमान अर्हासि तन्वङ्गी कथं पद्म्यां व्रजसि अधः अनावृता अत्र विपिने किमर्थं गमनं तव दासी शतसमायुक्ता कथं न त्वं विनिर्गता राजपुत्री अप्सरावासी वद सत्यं वरानने धन्या माता यतः जाता धन्यो असौ जनकः तव वक्तुं त्वां नैव शक्तौ च भर्तुः भाग्यं तव अनगे देवलोक अधिका भूमिः इयं चैव सुलोचने प्रचलन् चरणः ते अद्य सम्पावयति भूतलम्। सौभाग्याश्च मृगाकामं ये त्वां पश्यन्ति वैवने ये च अन्ये पक्षिणः सर्वे भूरियं च अतिपावना स्तुत्या अलं तव च अर्थ्यर्थं सत्यं ब्रूहि सुलोचने पिता कस्ते पतिः क्व असौ द्रष्टुमिच्छा अस्ति सादरं। व्यास उवाच तयोः इति वचः श्रुत्वा राजकन्यातिसुन्दरी तौ उवाच तप आक्रान्ता देवपुत्री नृपात्मजा शर्यातितनयां मां वां वित्तं भार्यां मुनेः इह च्यवनस्य सतीं कान्तां पित्रा दत्तां यदृच्छया प्रतिरन्धो अस्ति मे देवौ वृद्धश्च अतीव तापसः तस्य सेवाम् अहोरात्रं करोमि प्रीतिमानसा। कौ युवां किम् इह आयातौ पतिः तिष्ठति च आश्रमे तत्र आगत्य प्रकुरुतम् आश्रमं च अद्य पावनं तद् आकर्ण्य वचः दस्रौ ऊचतुः तां नराधिप कथं त्वमपि कल्याणी पित्रा दत्ता तपस्विने व्राजसे अस्मिन् मनोदेशे विद्युत् सौदामिनी यथा न देवेषु अपि तुल्या हि तव दृष्टा अस्ति भामिनी। त्वं दिव्य अम्बरयोग्या असि शोभसे न अजिनैः वृता सर्व आभरणसंयुक्ता नील अलकवरूतिनी अहो विदेहे दुष्कलितं विचेष्टितं यदत्र रम्भोरुवने विषीदसि विरालनेत्रे अंदं इमां पतिं प्रिये मुनिं सम् आसाद्य जरातुरं वृषं वृतः तेन वृषं न शोभसे नवं वयः प्राप्य सुनृत्यपण्डिते मनोभवेन आशु शराः सुसन्दिताः पतन्ति कस्मिन् पतिः ईदृशः तव त्वम् अन्धभार्या नवयौवना अन्विता
कृतासि दात्रा ननु मन्दबुद्धिना न च येनम् अर्हसि असित आयते क्षणे पतिं त्वम् अन्यं कुरु चारुलोचने वृथा एव ते जीवितम् अम्बुजे क्षणे पतिं च सम्प्राप्य मुनिं गते क्षणं गत ईक्षणं वने निवासं च तथा अजिन अम्बर प्रधारणं योग्यतरं न मन्महे अतो अनवद्याङ्गी उभयोः त्वम् एकं वरं कुरुष्व अवहितासु लोचने किं यौवनं मानिनी सङ्करोषि वृथा मुनिं सुन्दरी सेवमाना किं सेवसे भाग्यविवर्जितं तं समुज्जितं पोषणरक्षणाभ्यां त्यक्त्वा मुनिं सर्वसुख अपवर्जितं भज अनवद्याङ्गी उभयोः त्वम् एकं त्वं नन्दने चैत्ररथे वने च कुरुष्व कान्ते पतितं विहारम् अन्धेन वृद्धेन कथं हि कालं विनेश्यसे मानिनी मानहीनं भूपात्मजा त्वं शुभलक्षणा च जानासि संसारविहारभावं भाग्येन हीना विजने वने अत्र कालं कथं वाहयसे वृथा च तस्माद् भजस्व पिकभाषिणी चारुवक्त्रे एवं द्वयोः तव मुसुकाय विशालनेत्रे देवालयेषु च कृशोदरी भुङ्क्ष्व भोगान् त्यक्त्वा मुनिं जरटम् आशु नृपेन्द्रपुत्री किं ते सुखं चात्र वने सुकेशी वृद्धेन सार्धं विजने मृगाक्षी सेवा तथा अन्धस्य नवं वयश्च किं ते मतं भूपतिपुत्री दुःखं शशिमुखी त्वम् अतीव सुकोमला फलजल आहरणं तव न उचितम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे अश्विनीकुमारयोः सुकन्यां प्रति बोधवचनवर्णनं नाम चतुर्थोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पंचमोऽध्यायः। व्यास उवाच तयोः तद्भाषितं श्रुत्वा वेपमाना नृपात्मजा धैर्यमालभ्य तौ तत्र बभाषे मितभाषिणी देवौ वां रविपुत्रौ च सर्वज्ञौ सुरसत्तमौ सती मां धर्मशीलां च नैवं वदितुमर्हतः पित्रा दत्ता सुरश्रेष्ठौ मुनये योगधर्मिणे कथं गच्छामि तं मार्गं पुंशली गणसेवितं द्रष्टा अयं सर्वलोकस्य कर्मसाक्षी दिवाकरः कश्यपाच्चैव सम्भूतः नैवं भाषितुमर्हतः कुलकन्यापतिं त्यक्त्वा कथम् अन्यं भजेत् नरम् असारे अस्मिन् इह संसारे जानन्तौ धर्मनिर्णयं यथा इच्छं गच्छतं देवौ शापं दास्यामि वा अनगौ सुकन्या अहं च शर्यातेः पतिभक्तिपरायणा। व्यास उवाच इति आकर्ण्य वचस्तस्याः नासत्य विस्मितौ वृषं तौ अब्रूथां पुनः तु येनां शङ्कमानौ भयं मुनेः राजपुत्री प्रसन्नौ ते धर्मेण वरवर्णिनी वरं वरय शुश्रोणि दास्यावः श्रेयसे तव जानीहि प्रमदे नूनम् आवां देवभिषग्वरौ युवानं रूपसम्पन्नं प्रकुर्यावः पतिं तव ततः त्रयाणाम् अस्माकं पतिम् एकतमं वृणु समानरूपदेहानां मध्ये चातुर्यपण्डिते सा तयोः वचनं श्रुत्वा विस्मिता स्वपतिं तदा गत्वा उवाच तयोः वाक्यं ताभ्याम् उक्तं यदद्भुतं। सुकन्या उवाच स्वामिन् सूर्यसुतौ देवौ सम्प्राप्तौ च्यवन आश्रमे दृष्टौ मया दिव्यदेहौ नासत्यौ भृगुनन्दन वीक्ष्य मां चारु सर्वाङ्गीं जातौ कामातुरौ उभौ कथितं वचनं स्वामिन् पतिं ते नवयौवनं दिव्यदेहं करिष्यावः चक्षुष्मन्तं मुनिं किल एतेन समयेन अद्य तं शृणु त्वं मया उदितं समान अवयवरूपं च करिष्यावः पतिं तव तत्र त्रयाणाम् अस्माकं पतिम् एकतमं वृणो तच्छ्रुत्वा अहम् इह आयाता प्रष्टुं त्वां कार्यम् अद्भुतं किं कर्तव्यम् अतः साधो ब्रूहि अस्मिन् कार्यसङ्कटे देवमायापि दुर्ज्ञेया न जाने कपटं तयोः यद आज्ञापय सर्वज्ञा तत् करोमि तव ईप्सितं व्यच्छवन उवाच गच्छ कान्ते अद्य नासत्यो वचनात् मम सुव्रते आनयस्व समीपं मे शीघ्रं देवभिषक्वरौ क्रियाताम् आशु तद्वाक्यं न अत्र कार्याविचारणा। व्यास उवाच एवं सा अनुज्ञाता तत्र गत्वा वचो अब्रवीत् क्रियताम् आशु नासत्यौ समयेन सुरोत्तमौ तच्छ्रुत्वा च अश्विनौ वाक्यं तस्याः तौ तत्र च आगतौ ऊचतु राजपुत्रीं तां पतिः तव विशतु अपः रूपार्थं च वनः तोर्णं ततो अम्बः प्रविवेशः अश्विनौ अपि पश्चात् तत्
प्रविष्टौ सर उत्तमं ततस्ते निःसृताः तस्मात् सरसः तत्क्षणात् त्रयः तुल्यरूपा दिव्यदेहाः युवानः सदृशाः किल दिव्यकुण्डलभूषाढ्याः समान अवयवाः तथा ते अब्रुवन् सहिताः सर्वे वृणीष्व वरवर्णिनि अस्माकं ईप्सितं भद्रे पतिं त्वम् अमलानने यस्मिन् वापि अधिका प्रीतिः तं वृणुष्व वरानने। व्यास उवाच सा दृष्ट्वा तुल्यरूपान् स्थान् समान वयसः तथा एकस्वरान् तुल्यवेषान् त्रीन् वै देवसुतोपमान् सा तु संशयमापन्ना वीक्ष्य तान् सदृश आकृतीन् अजानन्ती पतिं सम्यक् व्याकुला सम् अचिन्तयत् किं करोमि त्रयः तुल्याः कं वृणोमि न वेद्मि अहं पतिं देवसुताः हि एते संशये पतितास्मि अहम् इन्द्रजालम् इदं सम्यक् देवाभ्याम् इह कल्पितं कर्तव्यं किं मया च अत्र मरणं समुपागतं न मया पतिम् उत्सृज्य वरणीयः कथञ्चन देवः तु आधुनिकः कश्चित् अपि एषा मम धारणा इति संचिन्त्य मनसा परां विश्वेश्वरीं शिवां दद्यो भगवतीं देवीं तुष्टावच कृशोदरी। सुकन्या उवाच शरणं त्वां जगन्मातः प्राप्ता अस्मि भृशदुःखिता रक्ष मे अद्य सती धर्मं नमामि चरणौ तव नमः पद्मोद्भवे देवी नमः शङ्करवल्लभे विष्णुप्रिये नमो लक्ष्मी वेदमाताः सरस्वती इदं जगत्त्वया सृष्टं सर्वं स्थावर जंगमं पासीत्वम् इदम् अव्यग्र तथा अत्सि लोकशान्तये ब्रह्म विष्णुमहेशानां जननी त्वं सुसम्मता बुद्धिदा असि त्वम् अज्ञानां ज्ञानिनां मोक्षदा सदा आज्ञा त्वं प्रकृतिः पूर्णा पुरुषप्रिय दर्शना भुक्तिमुक्तिप्रदासी त्वं प्राणिनां विशद आत्मनाम् अज्ञानं दुःखता कामं सत्त्वानां सुखसाधना सिद्धिदा योगिनाम् अम्ब जयदा कीर्तिदा पुनः शरणं त्वां प्रपन्नास्मि विस्मयं परमं गता पतिं दर्शय मे मातः मग्ना अस्मि शोकसागरे देवाभ्यां चरितं कूटं कं वृणोमि विमोहिता पतिं दर्शय सर्वज्ञे विदित्वा मे सतीव्रतं व्यास उवाच एवं स्तुता तदा देवी तथा त्रिपुरसुन्दरी हृदये अस्याः तदा ज्ञानं ददौ आशु सुखोदयं निश्चित्य मनसा तुल्यवयः रूपधरान् सती प्रसमीक्ष्य तु तान् सर्वान् वव्रे बाला स्वकं पतिं मृते अथ च्यवने देवौ सन्तुष्टौ तौ बभूवतुः सती धर्मं समालोक्य सम्प्रीतौ ददतुः वरं भगवत्याः प्रसादेन प्रसन्नौ तौ सुरोत्तमौ मुनिम् आमन्त्र्य तरसा गमनाय उद्यतौ उभौ लब्ध्वा तु च्यवनः रूपं नेत्रे भार्यां च यौवनम् हृष्टः अब्रवीत् महातेजाः तौ नासत्यौ इदं वचः उपकारः कृतो अयं मे युवाभ्यां सुरसत्तमौ किं रमयुमि सुखं प्राप्तं संसारे अस्मिन् अनुत्तमे प्राप्य भार्यां सुखे शान्तां दुःखं मे अभवत् अन्वहम् अन्धस्य च अतिवृद्धस्य भोगहीनस्य कानने युवाभ्यां नयने दत्ते यवनं रूपम् अद्भुतं सम्पादितं ततः किञ्चित् उपकर्तुम् अहं ब्रुवे उपकारिणी मित्रे यः न उपकुर्यात् कथञ्चन तं दिगस्तु नरं देवो भवेच्च ऋणवान् भुवि तस्मात् अहं वाञ्छितं किञ्चित् दातुमिच्छामि साम्प्रतम् आत्मनः ऋणमोक्षाय देवेशौ नूतनस्य च प्रार्थितं वां प्रदास्यामि यद् अलभ्यं सुरासुरैः ब्रुवातां वां मनोदिष्टं प्रीतो अस्मि सुकृतेन वां श्रुत्वा तौ तु मुनेः वाक्यम् अभिमन्त्र्य परस्परं तम् ऊचतुः मुनिश्रेष्ठं सुकन्या सहितं स्थितं मुने पितुः प्रसादेन सर्वं नः मनसा ईप्सितम् उत्कण्ठा सोमपानस्य वर्तते नौ सुरैः सह भिषजौ इति देवेन निषिद्धौ क्षमसग्रहे शक्रेण वितते यज्ञे ब्रह्मणः कनकाचले तस्मात् त्वमपि धर्मज्ञ यदि शक्तो असि तापस कार्यम् एतद् हि कर्तव्यं वाञ्छितं नौ सुसम्मतम् एतद् विज्ञाय वा ब्रह्मन् कुरु वां सोमपायिनौ पिपासा अस्ति सुदुष्प्रापा त्वत्तः सम् उपास्यति
च्यवनः तु तयोः प्राह तच्छ्रुत्वा वचनं मृदु यदहं रूपसम्पन्नः वयसा च समन्वितः कृतः भवद्भ्यां वृद्धः सन् भार्यां च प्राप्तवान् इति तस्मात् युवां करिष्यामि प्रीत्या अहं सोमपायिनौ मिषतः देवराजस्य सत्यमेतद् ब्रवीमि अहं राज्ञः तु वितते यज्ञे शर्यातेः अमितद्युते इति आकर्ण्य वचः हृष्टौ तौ दिवं प्रति जग्मतुः च्यवनः तां गृहीत्वा तु जगाम आश्रममण्डलम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे अश्विभ्यां च्यवनद्वारा सोमपानाय प्रतिज्ञा वर्णनं नाम पञ्चमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षष्ठोऽध्यायः। जनमेजय उवाच च्यवनेन कथं वैद्यौ तौ कृतौ सोमपायिनौ वचनं च कथं सत्यं जातं तस्य महात्मनः मानुषस्य बलं कीदृग्देवराजबलं प्रति निषिद्धौ भिषजौ तेन कृतौ तौ सोमपायिनौ धर्मनिष्ठ तद आश्चर्यं विस्तरेण वद प्रभो चरितं च्यवनस्य अद्य श्रोतुकामो अस्मि सर्वथा। व्यास उवाच निशामय महाराज चरितं परम अद्भुतं च्यवनस्य मके तस्मिन् शर्यातेः भुवि भारत सुकन्यां सुन्दरीं प्राप्य च्यवनः सुरसन्निभः विजहार प्रसन्नात्मा देवकन्यामिव अपरः कदाचित् अथ शर्याति भार्या चिन्तातुराभृशं पतिं प्राह वेपमाना वचनं रुदति प्रिया राजन् पुत्री त्वया दत्ता मुनये अन्दाय कानने मृता जीवति वासा वा सा तु द्रष्टव्या सर्वथा त्वया गच्छनाथ मुनेः तावद् आश्रमं द्रष्टुम् आदरात् किं करोति सुकन्या सा प्राप्य नाथं तथाविधं पुत्री दुःखेन राजर्षे दग्धास्मि सर्वथा हृदि ताम् आनय विशालाक्षीं तपक्षामां मदन्तिके पश्यामि सर्वथा पुत्री कृशाङ्गीं वल्कलावृताम् अन्धं पतिं समासाद्य दुःखभाजं कुशोदरीं शयातिरुवाच गच्छामः अद्य विशालाक्षी सुकन्यां द्रष्टुम् आदरात् प्रियपुत्रीं वरारोहे मुनिं तं संशितव्रतं व्यास उवाच एवमुक्त्वा तु शर्यातिः कामिनीं शोकसङ्कुलां जगामरथम् आरुह्य त्वरितश्च आश्रममुनेः गत्वा आश्रमसमीपे तु तम् अपश्यत् महीपतिः नव यौवनसम्पन्नं देवपुत्रोपमं मुनिं तं विलोक्य अमर आकारं विस्मयं नृपतिः गतः किं कृतं कुत्सितं कर्म पुत्र्या लोकविगर्हितं निगतो असौ मुनिः वृद्धः तु अनया अन्यः पतिः कृतः कामपीडितया कामं प्रशान्तः अपि अतिनिर्धनः दुस्सहो अयं पुष्पधन्वा विशेषेण च यौवने कुले कलङ्कः सुमहान् अनया मानवे कृतः दिक् तस्य जीवितं लोके यस्य पुत्रीः कुत्सिता सर्वपापैः तु दुःखाय पुत्री भवति देहिनां मया तु अनुचितं कर्म कृतं स्वार्थस्य सिद्धये वृद्धाय अन्धाय या दत्ता पुत्री सर्वात्मना किल कन्या योग्याय दातव्या पित्रा सर्वात्मना किल तादृशं हि फलं प्राप्तं यादृशं वै कृतं मया हन्मि चेद् अद्य तनयां दुःशीलां पापकारिणीं स्त्रीहत्या दुस्तरा स्यात् मे तथा पुत्रया विशेषतः मनुवंशः तु विख्यातः स कलङ्कः कृतः मया लोक अपवादः बलवान् दुस्त्याज्या स्नेहशृङ्खला किं करोमि इति चिन्ता अब्धौ यदा मग्नः स पार्थिवः सुकन्यया तदा दैवात् दृष्टः चिन्ताकुलः पिता सा दृष्ट्वा तं जगाम आशु सुकन्या पितुरन्तिके गत्वा पप्रच्छ भूपालं प्रेमपूरितमानसा किं विचारयसे राजन् चिन्ता व्याकुलित आननः उपविष्टं मुनिं वीक्ष्य युवानम् अम्बुजक्षणं ये हि पुरुषव्याघ्र प्रणमस्व पतिं मम मा विषादं नृपश्रेष्ठ साम्प्रतं कुरु मानव। व्यास उवाच इति पुत्र्या वचः श्रुत्वा शर्याति क्रोधपीडितः प्रोवाच वचनं राजा पुरस्तां तनयां ततः राजोवाच क्व मुनिश्च्यवनः पुत्री वृद्धः अन्धतापसोत्तमः को अयं युवा मदोन्मत्तः सन्देहो अत्र महान् मम मुनिः किं निहतः पापे त्वया दुष्कृतकारिणी मुनिं किं निहतः पापे त्वया दुष्कृतकारिणी नूतनः असौ पतिः कामात्
कृतः कुलविनाशिनी सो अहं चिन्तातुरः तं न पश्यामि आश्रमसंस्थितं किं कृतं दुष्कृतं कर्म कुलटाचरितं किल निमग्नो अहं दुराचारे शोक अब्धौ त्वत्कृते अधुना दृष्ट्वा येनं पुरुषं दिव्यम् अदृष्ट्वा च्यवनं मुनिं विहस्यतम् उवाच आशु सा श्रुत्वा वचनं पितुः गृहीत्वा आनीय पितरं भर्तुः अन्तिकम् आदरात् च्यवनः असौ मुनिः तात जामाता ते न संशयः अश्विभ्याम् ईदृशः कान्तः कृतः कमललोचनः यदृच्छया अत्र सम्प्राप्तौ नासत्यौ आश्रमे मम ताभ्यां करुणया नूनं च्यवनः तादृशः कृतः न अहं तव सुतातात तथास्यां पापकारिणी यथा त्वं मन्यसे राजन् विमूढः रूपसंशये प्रणम त्वं मनिं राजन् भार्गवं च्यवनं पितः आपृच्छ कारणं सर्वं कथयिष्यति विस्तरम् इति श्रुत्वा वचः पुत्र्याः शर्यातिः त्वरितः तदा प्रणनाम मुनिं तत्र गत्वा पप्रच सादरं राजोवाच कथयस्व स्ववृत्तान्तं भार्गव आशु यथा उचितं नयने च कथं प्राप्ते क्व गता ते जरा पुनः संशयो अयं महान् मे अस्ति रूपं दृष्ट्वा अतिसुन्दरं वद विस्तरतः ब्रह्मन् श्रुत्वा अहं सुखम् आप्नुयाम् च्यवन उवाच नासत्यौ अत्र सम्प्राप्तौ देवानां विषजौ उभौ उपकारः कृतः ताभ्यां कृपया नृपसत्तम मया ताभ्यां वरो दत्तः उपकारस्य हेतवे करिष्यामि मखे राज्ञः भवन्तौ सोमपायिनौ एवं मया वयः प्राप्तं लोचने विमले तथा स्वस्थः भव महाराज संविशस्व आसने शुभे इत्युक्तः स तु विप्रेण स भार्यः पृथ्वीपतिः सुख उपविष्टः कल्याणीः कथाश्चक्रे महात्मना अथ एनं भार्गवः प्राह राजानं परिसान्त्वयन् याजयिष्यामि राजन् त्वां संभारान् उपकल्पय मया प्रतिश्रुतं ताभ्यां कर्तव्यौ सोमपौ युवां तत्कर्तव्यं नृपश्रेष्ठ तव यज्ञे अतिविस्तरे इन्द्रं निवारयिष्यामि क्रुद्धं तेजोबलेन वै पाययिष्यामि राजेन्द्र सोमं सोममखे तव ततः परमसन्तुष्टः शर्यातिः पृथ्वीपतिः च्यवनस्य महाराज तद्वाक्यं प्रत्यपूजयत् सम्मान्य च्यवनं राजा जगाम नगरं प्रति स भार्यः च अतिसन्तुष्टः कुर्वन् वार्तां मुनेः किल प्रशस्ते अगनि यज्ञीये सर्वकाम समृद्धिमान् कारयामास शर्यातिः यज्ञ आयतनम् उत्तमं समानीय मुनीन् पूज्यान् वसिष्ठप्रमुखान् असौ भार्गवः याजयामास च्यवनः पृथिवीपतिं विदते तु तथा यज्ञे देवाः सर्वे स वासवाः आजग्मुहुश्च अश्विनौ तत्र सोमार्थम् उपजग्मतुः इन्द्रः तु शङ्कितः तत्र वीक्ष्य तौ अश्विनौ उभौ पप्रच च सुरान् सर्वान् किम् एतौ समुपागतौ चिकित्सकौ न सोम अर्हौ केन आनीतौ इह इति च न अब्रुवन् अमराः तत्र राज्ञः तु वितते मखे अगृह्णात् च्यवनः सोमम् अश्विनः देवयोः तदा अश्विनोः देवयोः तदा शक्रः तं वारयामास मा गृहाण एतयोः ग्रहं तम् आह च्यवनः तत्र कथम् एतौ रवेः सुतौ न ग्रहार्हौ न च नासत्यौ ब्रूहि सत्यं शचीपदे न शङ्करौ समुत्पन्नौ धर्मपत्नीसुतौ रवेः खेन दोषेण देवेन्द्र न अर्हौ सोमं भिषक्वरौ निर्णयो अत्र मखे शक्र कर्तव्यः सर्वदेवतैः ग्राहयिष्यामि अहं सोमं कृतौ तौ सोमपौ मया प्रेरितः असौ मया राजा मकाय मधु मघवन् किल एतदर्थं करिष्यामि सत्यं मे वचनं विभो आभ्याम् उपकृतं शक्र तथा दत्तं नवं वयः तस्मात् प्रत्युपकारः तु कर्तव्यः सर्वथा मया इन्द्र उवाच चिकित्सकौ कृतौ एतौ नासत्यौ निन्दितौ सुरैः उभौ एतौ न सोमार्हौ मा गृहाण एतयोः ग्रहं व्यश्च्यवन उवाच अहल्याजार संयच्छ कोपं च अद्य निरर्थकं वृत्रघ्न किं हि नासत्यौ न सोमार्हौ सुर आत्मजौ एवं विवादे समुपस्थिते च न कोऽपि वाचं तमुवाच भूप ग्रहं तयोः भार्गवतिग्मतेजाः सङ्ग्राहयामास तपोबलेन इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां सप्तमस्कन्धे च्यवनेन अश्विनोः कृते सोमपान अधिकार
अधिकारत्व चेष्टावर्णनं नाम षष्ठोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ सप्तमोऽध्यायः। व्यास उवाच दत्ते गृहे तु राजेन्द्र वासवः कुपितः वृषं प्रोवाच च्यवनं तत्र दर्शयन् बलमात्मनः मा ब्रह्मबन्धो मर्यादाम् इमां त्वं कर्तुमर्हसि वदिष्यामि द्विषन्तं त्वां विश्वरूपमिव अपरं। च्यवन उवाच मा अवमंस्ता महात्मानो रूपद्रविणवर्चसा यौ चक्रतुः मां मघवन् वृन्दारकम् इव अपरं ऋते त्वां विबुधाश्च अन्ये कथं वा ददते ग्रहम् अश्विनौ अपि देवेन्द्र देवौ विद्धि परन्तपौ। इन्द्र उवाच विषजौ न अर्हतः कामं ग्रहं यज्ञे कथञ्चन यदि दित्सति मन्दात्मन् शिरश्चेत्स्यामि साम्प्रतम् अनादृत्य व्यास उवाच अनादृत्य तु तद्वाक्यं वासवस्य च भार्गवः ग्रहं तु ग्राहयामास भर्त्सयन् इव तं वृषं सोमपात्रं यदा ताभ्यां गृहीतुं तु पिपासया समीक्ष्य बलभित् देव इदं वचनमब्रवीत् आभ्याम् अर्थाय सोमं त्वं ग्राहयिष्यसि चेत् स्वयं वज्रं तु प्रकरिष्यामि विश्वरूपमिव अपरं। वासवेन एव मुक्तस्तु भार्गवः च अतिगर्वितः जग्राह विधिवत् सोमम् अश्विभ्याम् अतिमन्युमान्। इन्द्रो अपि प्राक्षिपत् कोपात् वज्रम् अस्मै स्वम् आयुधं पश्यतां सर्वदेवानां सूर्यकोटिसमप्रभं। प्रेरितं च अशनिं प्रेक्ष्य च्यवनः तपसा ततः स्तम्भयामास वज्रं सह शक्रस्य अमिततेजसः कृत्यया स महाबाहुः इन्द्रं हन्तुमिह उद्यतः जुहौ अग्नौ श्रुतं हव्यं मन्त्रेण मुनिसत्तमः तत्र कृत्या समुत्पन्ना च्यवनस्य तपोबलात् प्रबलः पुरुषः क्रूरः बृहत्कायः महा असुरः मदो नाम महाघोरः भयदः प्राणिनामिह शरीरे पर्वत आकारः तीक्ष्णदंष्ट्रः भयानकः चतस्रश्च आयतादंष्ट्र योजनानां शतम् इतरे तु अस्य दशनाः बभूवुः दशयोजनाः बाहू पर्वतसङ्काशौ आयतौ क्रूरदर्शनौ जिह्वातो भीषणा क्रूरा लेलिहाना नभस्थलं ग्रीवातो गिरिशृङ्गाभा कठिना भीषणा वृषं नकाः व्याघ्रनखप्रख्याः केशाः च अतीव भीषणाः शरीरं कज्जलाभं च शरीरं कज्जल आभं च तस्य च आस्यं भयानकं नेत्रे दावानलप्रख्ये भीषणे अतिभयानके हनुः एका स्थिता तस्य भूमौ एका दिवं गता एवंविध समुत्पन्नः मदो नाम बृहत्तनुः तं विलोक्य सुरा सर्वे भयमाजग्मुः रंहसा। इन्द्रो अपि भयतं त्रस्तः युद्धाय न मनोददे दैत्यः अपि वदने कामं वज्रमादाय संस्थितः व्याप्तं नभो घोरदृष्टिः ग्रसन् इव जगत्त्रयं स भक्षयिष्यन् संक्रुद्धः शतक्रतुम् उपाद्रवत् चुक्रुषुश्च सुराः सर्वे हतास्मा इति संस्थिताः। इन्द्रः स्तम्भितबाहुः तु मुमुक्षुः वज्रम् अन्तिकात् न शशाक पविं तस्मिन् प्रहर्तुं पाकशासनः वज्रहस्तः सुरेशानः तं वीक्ष्य कालसन्निभं सस्मार मनसा तत्र गुरुं समयकोविदं स्मरणात् आजगाम आशु बृहस्पतिः उदारधीः गुरुः तत्समयं दृष्ट्वा विपत्तिसदृशं महत् विचार्य मनसा कृत्यं तम् उवाच शचीपतिं दुस्साध्यो अयं महामन्त्रैः तु अयं वज्रेण वासव असुरः मदसंज्ञः तु यज्ञकुण्डात् समुत्थितः तपोबलं ऋषेः सम्यक् च्यवनस्य महाबलः अनिवार्यः हि अयं शत्रुः त्वया देवैः तथा मया शरणं याहि देवेश च्यवनस्य महात्मनः स निवारयिता नूनं कृत्याम् आत्मकृतां किल न निवारयितुं शक्ताः शक्तिभक्तऋषं क्वचित्। व्यास उवाच इत्युक्तः गुरुना शक्रः तदा गच्छन् मुनिं प्रति प्रणम्य शिरसा नम्रः तम् उवाच भयान्वितः क्षमस्व मुनिशार्दूल शमय असुरम् उद्यतं
प्रसन्नः भव सर्वज्ञ वचनं ते करोमि अहं सोम अर्हौ अश्विनौ एतौ अद्य प्रभृति भार्गव भविष्यतः सत्यमेतत् वचः विप्र प्रसीद मे मिथ्या तेन उद्यमः हि एष भवतु एव तपोधन जाने त्वमपि धर्मज्ञ मिथ्या नैव करिष्यसि सोमपौ अश्विनौ एतौ त्वत्कृतौ च सदैव हि भविष्यतश्च शर्यातेः कीर्तिस्तु विपुला भवेत् मया यद्हि कृतं कर्म सर्वथा मुनिसत्तम परीक्षार्थं तु विज्ञेयं तव वीर्यप्रकाशनं प्रसादं कुरु मे ब्रह्मन् मदं संहर च उत्थितं कल्याणं सर्वदेवानां तथा भूयः विधीयताम् एवमुक्तः तु शक्रेण च्यवनः परमार्थवित् सञ्जहार तपःकोपं समुत्पन्नं विरोधजं देवम् आश्वास्य संविघ्नं भार्गवः तु मदं ततः व्यभजत् स्त्रीषु पानेषु द्यूतेषु मृगयासु च मदं विभज्य देवेन्द्रम् आश्वास्य चकितम्बिया संस्थाप्य च सुरान् सर्वान् मकं तस्य न्यवर्तयत् ततस्तु संस्कृतं सोमं वासवाय महात्मने अश्विभ्यां सर्वधर्मात्मा पाययामास भार्गवः एवं तं च्यवनेन आर्यौ अश्विनौ रविपुत्रकौ विहितौ सोमपौ राजन् सर्वथा तपसः बलात् सरः तदपि विख्यातं जातं यूपविमण्डितम् आश्रमस्तु मुनेः सम्यक् पृथिव्यां विष्टुतः अभवत् शर्यातिः अपि सन्तुष्टः हि अभवत् तेन कर्मणा यज्ञं समाप्य नगरे जगाम सचिवैः वृतः राज्यं चकार धर्मज्ञः मनुपुत्रः प्रतापवान् आनर्तः तस्य पुत्रः अभूत् आनर्तात् रेवतः अभवत् सः अन्तःसमुद्रे नगरीं विनिर्माय कुशस्थलीम् आस्थितः अभुङ्क्त विषयान् आनर्तादीन् अरिन्दम तस्य पुत्रशतं जज्ञे काकुत्मी ज्येष्ठम् उत्तमं पुत्री च रेवती नाम्ना सुन्दरी शुभलक्षणा वरयोग्या यदा जाता तदा राजा च रेवतः चिन्तयामास राजेन्द्रः राजपुत्रान् कुल उद्भवान् रैवतं नाम च गिरिम् आश्रितः पृथिवीपतिः चकार राज्यं बलवान् आनर्तेषु नराधिपः विचिन्त्य मनसा राजा कस्मै देया मया सुता गत्वा पृच्छामि ब्रह्माणं सर्वज्ञं सुरपूजितम् इति सञ्चिन्त्य भूपालः सुताम् आधाय रेवतीं ब्रह्मलोकं जगाम आशु प्रष्टुकामः पितामहं यत्र देवाश्च यज्ञाश्च छन्दांसि पर्वताः तथा अब्दयः सरितश्चापि दिव्यरूपधराः स्थिताः ऋषयः सिद्धगन्धर्वाः पन्नगाः चारणास्तथा तस्थुः प्राञ्जलयः सर्वे स्तुवन्तश्च पुरातनाः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां सप्तमस्कन्धे रेवतस्य रेवती वरार्थं ब्रह्मलोकगमनवर्णनं नाम सप्तमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ अष्टमोऽध्यायः। जनमेजय उवाच संशयो अयं महान् ब्रह्मन् वर्तते मम मानसे ब्रह्मलोकं गतः राजा रेवती संयुतः स्वयं मया पूर्वं श्रुतं कृष्णं ब्राह्मणेभ्यः कथान्तरे ब्राह्मणः ब्रह्मवित् शान्तः ब्रह्मलोकम् अवाप्नुयात्। राजा कथं गतः तत्र रेवती संयुतः स्वयं सत्यलोके अतिदुष्प्रापे भूर्लोकात् इति संशयः मृतः स्वर्गम् अवाप्नोति सर्वशास्त्रेषु निर्णयः मानुषेण तु देहेन ब्रह्मलोके गतिः कथं स्वर्गात् पुनः कथं लोके मानुषे जायते गतिः एतन्मे संशयं विद्वन् चेतुमर्हसि साम्प्रतं यथा राजा गतः तत्र प्रष्टुकामः प्रजापतिं व्यास उवाच मेरोः तो शिखरे राजन् सर्वे लोकाः प्रतिष्ठिताः इन्द्रलोकः वह्निलोकः या च संयमनीपुरी तथैव सत्यलोकश्च कैलासश्च तथा पुनः वैकुण्ठश्च पुनः तत्र वैष्णवं पदम् उच्यते यथा अर्जुनः शक्रलोके गतः पार्थः धनुर्धरः
पञ्चवर्षाणि कौन्तेयः स्थितः तत्र सुरालये मानुषेण एव देहेन वासवस्य च सन्निधौ तथैव अन्ये अपि भूपालाः ककुस्तप्रमुखाः किल सर्वलोकगतयः पश्चात् दैत्याः चापि महाबलाः जित्वा इन्द्रसदनं प्राप्य संस्थिताः तत्र कामतः महाभिषः पुरा राजा ब्रह्मलोकं गतः स्वराट् आगच्छन्तीं नृपः गङ्गाम् अपश्यत् च अतिसुन्दरीं वायुना अम्बरम् अस्याः तु दैवात् अपहृतं नृप किञ्चित् नग्ना नृपेण अथ द्रष्टा सा सुन्दरी तथा स्मितं चकार कामार्तः सा च किञ्चित् जहास वै ब्रह्मणा तौ तदा दृष्टौ शक्तौ जातौ वसुन्धरां वैकुण्ठे अपि सुराः सर्वे पीडिताः दैत्यदानवैः गत्वा हरिं जगन्नाथम् अस्तुवन् कमलापतिं सन्देहः न अत्र कर्तव्यः सर्वथा नृपसत्तम गम्याः सर्वे अपि लोकाः स्युः मानवानां नराधिप अवश्यं कृतपुण्यानां तापसानां नराधिप पुण्यसद्भाव एव अत्र गमने कारणं नृप तथैव यजमानानां यज्ञेन भावित आत्मनां जनमेजय उवाच रेवतः रेवतीं कन्यां गृहीत्वा चारुलोचनाम् ब्रह्मलोकं गतः पश्चात् किं कृतं तेन भूभुजा ब्रह्मणा किं समादिष्टं कस्मै दत्ता सुता पुनः तत्सर्वं विस्तरात् ब्रह्मन् कथय त्वं मम अधुना व्यास उवाच निशामय महीपाल राजा रेवतकः किल पुत्र्या वरं परिप्रष्टुं ब्रह्मलोकं गतो यदा आवर्तमाने गन्धर्वे स्थितः लब्धक्षणः क्षणं शृण्वन् न तृप्यद् दृष्टात्मा सभायां तु स कन्यकः समाप्ते तत्र गान्धर्वे प्रणम्य परमेश्वरं दर्शयित्वा सुतां तस्मै स्व अभिप्रायं निवेदयत् राजोवाच वरं कथय देवेश कन्या इयं मम पुत्रिका देया कस्मै मया ब्रह्मन् प्रष्टुं त्वां समुपागतः बहवः राजपुत्राः मे वीक्षिताः कुलसम्भवाः कस्मिंश्चित् मे मनः कामन् न उपतिष्ठति चञ्चलं तस्मात् त्वां देवदेवेश प्रष्टुम् अत्र आगतः अस्मि अहं तदा आज्ञापय सर्वज्ञ योग्यं राजसुतं वरं कुलीनं बलवन्तं च सर्वलक्षणसंयुतं दातारं धर्मशीलं च राजपुत्रं समादिश व्यास उवाच तद् आकर्ण्य जगत्कर्ता वचनं नृपतेः तथा तम् उवाच हसन्वाक्यं दृष्ट्वा कालस्य पर्ययं ब्रह्मोवाच राजपुत्राः त्वया राजन् वरा ये हृदये कृताः ग्रस्ताः कालेन ते सर्वे स पितृपौत्र बान्धवाः 27तमो अद्य एव द्वापरः तु प्रवर्तते वंशजाः ते मृताः सर्वे पुरी दैत्यैः विलुण्ठिता सोमवंशः उद्भवः तत्र राजा राज्यं प्रशास्तिः उग्रसेना इति ख्यातः मधुराधिपतिः किल ययातिवंशसम्भूतः राजा माथुरमण्डले उग्रसेन आत्मजः कंसः सुरद्वेषी महाबलः दैत्य अंशः पितरं सोऽपि कारागारं निवेशयत् स्वयं राज्यं चकार असौ नृपाणां मदगर्वितः मेदिनी च अतिभारार्ता ब्रह्माणं शरणं गता दुष्टराजन्यसैन्यानां भारेण अति आकुला अंशावतरणं तत्र गतितं सुरसत्तमैः वासुदेवः समुत्पन्नः कृष्णः कमललोचनः देवक्यां देवरूपिण्यां यो असौ नारायणः मुनिः तपश्चचार दुस्साध्यं धर्मपुत्रः सनातनः गङ्गातीरे नरसकः पुण्ये बदरिकाश्रमे सो अवतीर्णः यदुकुले वासुदेवः अपि विश्रुतः तेन असौ निगतः पापः कंसः कृष्णेन सत्तमः उग्रसेन
रावणाय राज्यं वै दत्तं हत्वा खलं सुतं कंसस्य श्वशुरः पापः जरासन्धः महाबलः आगत्य मथुरां क्रोधात् चकार संगरं मुदा कृष्णेन असौ जितः संख्ये जरासन्धः महाबलः प्रेषयामास युद्धाय स बलं यवनं ततः श्रुत्वा आयान्तं महाशूरं स सैन्यं यवनाधिपं कृष्णः तु मथुरां त्यक्त्वा पुरी द्वारवतीम् अगात् प्रवग्नां तां पुरीं कृष्णः शिल्पिभिः सह संगतैः कारयामास दुर्गाढ्यां हट्टशाला विमण्डिताम् जीर्णोद्धारं पुरः कृत्वा वासुदेवः प्रतापवान् उग्रसेनं च राजानं चकार वशवर्तिनं यादवान् स्थापयामास द्वारवत्यां यदुत्तमः वासुदेवः तु तत्र अद्य वर्तते बान्धवैः सह तस्य अग्रजः स विख्यातः बलदेवः कलायुधः शेष अंशः मुसलीवीरः वरः अस्तु तव सम्मतः संकर्षणाय देहि आशु कन्यां कमललोचनां रेवतीं बलभद्राय विवाहविधिना ततः दत्त्वा पुत्रीं नृपश्रेष्ठ गच्छत्वं बदरिकाश्रमं तपः तप्तुं सुर आरामं पावनं कामदं नृणां व्यास उवाच इति राजा समादिष्टः ब्रह्मणा पद्मयोनिना जगामतरसा राजन् द्वारकां कन्यया अन्वितः ददौ तां बलदेवाय कन्यां वै शुभलक्षणां ततः तप्त्वा तपस्तीव्रं नृपतिः कालपर्यये जगाम 13 आवासं त्यक्त्वा देहं सरित्तटे राजोवाच भगवन् महदाश्चर्यं भवता सम् उदाहृतं रेवतः तु स्थितः तत्र ब्रह्मलोके सुता अर्थतः युगानां तु गतं तत्र 108 किल कन्या वृद्धा न संजाता राजा वा अतितरां नु किम् एतावन्तं तथा कालम् आयुः पूर्णं तयोः कथं व्यास उवाच न जरा क्षुत्पिपासा वा न मृत्युः न भयं पुनः न तु ग्लानिः प्रभवति ब्रह्मलोके सदा अनग मेरुं गतस्य शर्यातेः सन्तति राक्षसैः हता गताः कुशस्थलीं त्यक्त्वा भयभीताः इतस्ततः मनोश्चक्षुवतः पुत्र उत्पन्नः वीर्यवत्तरः इक्ष्वाकुः इति विख्यातः सूर्यवंशकरः तु सः वंशार्थं तप आतिष्ठत् देवीं ध्यात्वा निरन्तरं नारदस्य उपदेशेन प्राप्य दीक्षाम् अनुत्तमाम् तस्य पुत्रशतं राजन् इक्ष्वाकोः इति विश्रुतं विकुक्षिः प्रथमः तेषां बलवीर्यसमन्वितः अयोध्यायां स्थितः राजा इक्ष्वाकुः इति विश्रुतः शकुनिप्रमुखाः पुत्राः 50 बलवत्तराः उत्तरापतदेशस्य रक्षितारः कृताः किल दक्षिणस्यां तथा राजन् आदिष्टाः तेन ते सुताः 40 तथा 8 च रक्षणार्थं महात्मना अन्यौ 2 संस्थितौ पार्श्वे सेवार्थं तस्य भूपतेः इति श्रीमद्भागवते देवी भागवते महापुराणे 18सहस्रां संहितायां 7मस्कन्धे इक्ष्वाकुवंशवर्णनं नाम 8मोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ 9मोऽध्यायः। व्यास उवाच कदाचित् अष्टकाश्राद्धे विकुक्षिं पृथिवीपतिः आज्ञापयत् असम्मूढः मांसम् आनय सत्वरं मेद्यं श्राद्धार्थम् अधुना वने गत्वा सुत आदरात् इत्युक्तः असौ तथा इति आशु जगाम वनम् अस्त्रभृत् गत्वा जगान बाणैः स वराहान् सोकरान् मृगान् शशांश्चापि परिश्रान्तः बभूव अत बुभुक्षितः विस्मृता च अष्टका तस्य शशं च अददत् असौ वने शेषं निवेदयामास पित्रे मांसम् अनुत्तमं प्रोक्षणाय सम् आनीतं मांसं दृष्ट्वा गुरुः तदा अनर्हम् इति तज्ज्ञात्वा चुकोप मुनिसत्तमः भुक्तशेषं तु न श्राद्धे प्रोक्षणीयम् इति स्थितिः राज्ञे निवेदयामास वसिष्ठः पाकदूषणं पुत्रस्य कर्म तज्ञा ज्ञात्वा भूपतिः गुरुणा उदितं चुकोप विधिलोपार्थं
देशात् निस्सारयत् ततः शशाद इति विख्यातः नाम्ना जातः नृपात्मजः गतो वने शशादः तु पितृकोपात् असम्भ्रमः वन्येन वर्तयन् कालं नीतवान् धर्मतत्परः पितरि उपरते राज्यं प्राप्तं तेन महात्मना शशादः अकरोत् राज्यं अयोध्यायाः पतिः स्वयं यज्ञान् अनेकशः पूर्णां शकार सरयूतटे शशादस्य अभवत्पुत्रः ककुस्थ इति विश्रुतः तस्य एव नामभेदात् वै इन्द्रवाहः पुरञ्जयः जनमेजय उवाच नामभेदः कथं जातः राजपुत्रस्य च अनग कारणं ब्रूहि मे सर्वं कर्मणा येन च अभवत् व्यास उवाच शशादे स्वर्गते राजा ककुस्थ इति च अभवत् राज्यं चकार धर्मज्ञः पितृपैतामहं बलात् एतस्मिन् अन्तरे देवाः दैत्यैः सर्वे पराजिताः जग्मुः त्रिलोक अधिपतिं विष्णुं शरणम् अव्ययम् तान् प्रोवाच महाविष्णुः तदा देवान् सनातनः विष्णुरुवाच पार्ष्णिग्राहं महीपालं प्रार्थयन्तो शशादजं स हनिष्यति वै दैतेयान् संग्रामे सुरसत्तमाः आगमिष्यति धर्मात्मा साहाय्यार्थं धनुर्धरः पराशक्तेः प्रसादेन सामर्थ्यं तस्य च अतुलं हरेः सुवचना देवाः ययुः सर्वे स वासवाः अयोध्यायां महाराज शशादतनयं प्रति तान् आगतान् सुरान् राजा पूजयामास धर्मतः पप्रच्छ आगमने राजा प्रयोजनम् अतन्द्रितः राजोवाच धन्यो अहं पावितश्च अस्मि जीवितं सफलं मम यद् आगत्य गृहे देवाः ददुश्च दर्शनं महत् ब्रुवन्तु कृत्यं देवेशाः दुस्साध्यम् अपि मानवैः करिष्यामि महत्कार्यं सर्वथा भवतां महत् देवा ऊचुः साहाय्यं कुरु राजेन्द्र सखा भव शचीपतेः संग्रामे जय दैत्येन्द्रान् दुर्जयान् त्रिदशैरपि पराशक्तिप्रसादेन दुर्लभं नास्ति ते क्वचित् विष्णुना प्रेरिताः च एवम् आगताः तव सन्निधौ राजोवाच पार्ष्णिग्राहः भवामि अद्य देवानां सुरसत्तमाः इन्द्रः मे वाहनं तत्र भवेत् यदि सुराधिपः संग्रामं तु करिष्यामि दैत्यैः देवकृते अधुना आरुह्य इन्द्रं गमिष्यामि सत्यमेतत् ब्रवीमि अहं तदा ऊचुः वासवं देवाः कर्तव्यं कार्यम् अद्भुतं पत्रं भव नरेन्द्रस्य त्यक्त्वा लज्जां शचीपते लज्जामानः तदा शक्रः प्रेरितः हरिणा वृषं बभूव वृषभः तूर्णं रुद्रस्य इव अपरः महान् तम् आरुरोह राजा असौ संग्रामगमनाय वै स्थितः ककुदी येन अस्य ककुस्तः तेन च अभवत् इन्द्रो वाहकः कृतः येन तेन नाम्ना इन्द्रवाहकः पुरं जितं तु दैत्यानां तेन अभूच्च पुरञ्जयः जित्वा दैत्यान् महाबाहुः धनं तेषां प्रदत्तवान् पप्रच्छ च एवं राजर्षेः इति सख्यं बभूवः ककुस्तश्च अतिविख्यातः नृपतिः तस्य वंशजाः काकुस्ताः भुवि राजानः बभूवुः बहुविश्रुताः ककुस्तस्य अभवत् पुत्रः धर्मपत्न्यां महाबलः अनेनाविष्टुतः तस्य पृथुः पुत्रश्च वीर्यवान् विष्णोः अंशः स्मृतः साक्षात् पराशक्ति पद अर्चकः विश्वरन्दिः तु विज्ञेयः पृथोः पुत्रः नराधिपः चन्द्रः तस्य सुतः श्रीमान् राजा वंशकरः स्मृतः तत्सुतः युवनाश्वस्तु तेजस्वी बलवत्तरः शावन्तः युवनाश्वस्य जज्ञे परमधार्मिकः शावन्ती निर्मिता तेन पुरी शक्रपुरी समा बृहदश्वः तु पुत्रः अभूत् शावन्तस्य महात्मनः कुवलयाश्वः सुतः तस्य बभूव पृथिवीपतिः दुन्दुः नाम हतः दैत्यः तेन असौ पृथिवीतले दुन्दुमार इति विख्यातं नाम प्राप अतिविश्रुतम्
पुत्रः तस्य दृढाश्वः तु पालयामास मेदिनीं दृढाश्वस्य सुतः श्रीमान् हर्यश्व इति कीर्तितः निकुम्भः तत्सुतः प्रोक्तः बभूव पृथिवीपतिः बर्हणाश्वः निकुम्भस्य कृशाश्वः तस्य वैसुतः प्रसेनजित् कृशाश्वस्य बलवान् सत्यविक्रमः तस्य पुत्रः महाभागः यौवनाश्व इति विश्रुतः यौवनाश्वसुतः श्रीमान् मान्धाता इति महीपतिः अष्टोत्तरसहस्रं तु प्रासादाः येन निर्मिताः भगवत्याः तु तुष्ट्यर्थं महातीर्थेषु मानद मातृगर्भे न जातः असौ उत्पन्नः जनक उदरे निस्सारितः ततः पुत्रः कुक्षिम्बित्वा पितुः पुनः राजोवाच न श्रुतं न च दृष्टं वा भवता तद् उदाहृतम् असम्भाव्यं महाभाग तस्य जन्म यदा उदितं विस्तरेण वदस्व अद्य मान्धातुः जन्मकारणं राजा उदरे यदा उत्पन्नः पुत्रः सर्वाङ्गसुन्दरः व्यास उवाच यौवनाश्वः अनपत्यः अभूत् राजा परमधार्मिकः भार्याणां च शतं तस्य बभूव नृपतेः नृप राजा चिन्तापरः प्रायः चिन्तयामास नित्यशः अपत्यार्थे यौवनाश्वः दुःखितः तु वनं गतः ऋषीणामाश्रमे पुण्ये निर्विण्णः स च पार्थिवः मुमोच दुःखितः श्वासान् तापसानां च पश्यतां दृष्ट्वा तु दुःखितं विप्राः बभूवुश्चो कृपालवः तम् ऊचुः ब्राह्मणाः राजन् कस्मात् शोचसि पार्थिव किं ते दुःखं महाराज ब्रूहि सत्यं मनोगतं प्रतीकारं करिष्यामः दुःखस्य तव सर्वथा यौवनाशो उवाच राज्यं धनं सद् अश्वाः च वर्तन्ते मुनयः मम भार्याणां च शतं शुद्धं वर्तते विशदप्रभं न अरातिः त्रिषु लोकेषु कोऽपि अस्ति बलवान् मम आज्ञाकराः तु सामन्ताः वर्तन्ते मन्त्रिणः तथा एकं सन्तानजं दुःखं न अन्यत् पश्यामि तापसाः अपुत्रस्य गतिः नास्ति स्वर्गः नैव च तस्मात् शोचामि विप्रेन्द्राः सन्तानार्थं वृषं ततः वेदशास्त्रार्थतत्त्वज्ञाः तापसाश्च कृत आश्रमाः इष्टिं सन्तानकामस्य युक्तां ज्ञात्वा दिशन्तु मे कुर्वन्तु मम कार्यं वै कृपा चेत् अस्ति तापसाः व्यास उवाच तच्छ्रुत्वा वचनं राज्ञः कृपया पूर्णमानसाः कारयामासुः अव्यग्राः तस्य इष्टिम् इन्द्रदेवतां कलशः स्थापितः तत्र जलपूर्णः तु वाडवैः मन्त्रितः वेदमन्त्रैश्च पुत्रार्थं तस्य भूपतेः राजा तद्यज्ञसदनं प्रविष्टः त्रिषितः निशि विप्रान् दृष्ट्वा शयानान् स पपौ मन्त्रजलं स्वयं भार्यार्थं संस्कृतं विप्रैः मन्त्रितं विधिना उद्धृतं पीतं राज्ञा तृषार्थेन तद् अज्ञानात् नृपोत्तम उदकं कलशं दृष्ट्वा तदा विप्राः विशङ्किताः पप्रचुः ते नृपं केन पीतं जलम् इति द्विजाः राज्ञा पीतं विदित्वा ते ज्ञात्वा दैवबलं महत् इष्टिं समापयामासुः गताः ते मुनयः गृहान् गर्भं ददार नृपतिः ततो मन्त्रबलात् अथ ततः काले स उत्पन्नः कुक्षिम्बित्वा अस्य दक्षिणां पुत्रं निष्कासयामासुः मन्त्रिणः तस्य भूपतेः देवानां कृपया तत्र न ममार महीपतिः कं दास्यति कुमारो अयं मन्त्रिणः चुक्रुषुः वृषम् तदा इन्द्रः देशनीं प्रादात् मान्धाता इति अवदत्वचः सः अभवत् बलवान् राजा मान्धाता पृथिवीपतिः तद् उत्पत्तिस्तु भूपाल कथिता तव विस्तरात् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां सप्तमस्कन्धे मान्धाता उत्पत्तिवर्णनं नाम नवमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।
अथ दशमोऽध्यायः। व्यास उवाच बभूव चक्रवर्ती स नृपतिः सत्यसङ्गरः मान्दाता पृथिवीं सर्वाम् अजयन् नृपतीश्वरः दस्यवः अस्य भयत्रस्ताः ययुः गिरिगुहासु च इन्द्रेण अस्य कृतं नाम त्रसदस्युः इति स्फुटं तस्य बिन्दुमती भार्या शशबिन्दोः सुता अभवत् पतिव्रता सुरूपा च सर्वलक्षणसंयुता तस्य उत्पादयामास मान्दाता द्वौ सुतौ नृप पुरुकुत्सं सुविख्यातं मुचुकुन्दं तथा अपरं पुरुकुत्सा ततो अरण्यः पुत्रः परमधार्मिकः पितृभक्तिरतश्च अभूत् बृहदश्वः तद् आत्मजः हर्यश्वः तस्य पुत्रः अभूत् धार्मिकः परमार्थवित् तस्य आत्मजः त्रिधन्वा अभूत् अरुणः तस्य च आत्मजः अरुणस्य सुतः श्रीमान् सत्यव्रता इति श्रुतः सः अभूत् इच्छाचरः कामी मन्दात्मा हि अतिलोलुपः स पापात्मा विप्रभार्यां हृतवान् काममोहितः विवाहे तस्य विघ्नं स चकार नृपतेः सुतः मिलित्वा ब्राह्मणाः तत्र राजानम् अरुणं नृप ऊचुः वृषं सुदुःखार्ताः हताः स्मः इति च असकृत् पप्रच्छ राजा तान् विप्रान् दुःखितान् पुरवासिनः किं कृतं मम पुत्रेण भवताम् अशुभं द्विजाः तन्निशम्य द्विजाः वाक्यं राज्ञः विनयपूर्वकं तदा ऊचुः तु अरुणं विप्राः कृत आशीर्वचना वृषं ब्राह्मणा ऊचुः राजन् तव सुतेन अद्य विवाहे प्रकृताखिल विवाहिता विप्रकन्या भलेन बलिनाम्बर व्यास उवाच श्रुत्वा तेषां वचस्तत्यं राजा परमधार्मिकः पुत्रमाह वृता नाम कृतं ते दुष्टकर्मणा गच्छ दूरं सुमन्दात्मन् दुराचार गृहात्मम न स्थातव्यं त्वया पाप विषये मम सर्वथा कुपितं पितरं प्राह क्व गच्छामि इति वै मुहुः अरुणः तम् अत उवाच शोपाकैः सह वर्तय शोपचस्य कृतं कर्म द्विजदार अपहारणं तस्मात् तैः सह संसर्गं कृत्वा तिष्ठ यथा सुखं न अहं पुत्रेण पुत्रार्थी त्वया च कुलपांसन यथा इष्टं व्रज दुष्टात्मन् कीर्तिनाशः कृतः त्वया स निशम्य पितुर्वाक्यं कुपितस्य महात्मनः निश्चक्राम पुरा तस्मात् तरसा श्वपचान्ययौ सत्यव्रतः तदा तत्र शपाकैः सह वर्तते धनुर्बाणधरः श्रीमान् कवची करुणालयः यदा निष्कासितः पित्रा कुपितेन महात्मना गुरुणा अथ वसिष्ठेन प्रेरितः असौ महीपतिः तस्मात् सत्यव्रतः तस्मिन् बभूव क्रोधसंयुतः वसिष्ठे धर्मशास्त्रज्ञे निवारणपराङ्मुखे केनचित् कारणेन अथ पिता तस्य महीपतिः पुत्रार्थे असौ तपः तप्तुं पुरं त्यक्त्वा वनं गतः न ववर्ष तदा तस्मिन् विषये पाकशासनः समाद्वादश राजेन्द्र तेन धर्मेण सर्वथा विश्वामित्रः तदा दारान् तस्मिंस्तु विषये नृप सन्न्यस्य कौशिकीतीरे चचार विपुलं तपः कातरा तत्र सञ्जाता भार्या वै कौशिकस्य कुटुम्बभरणार्थाय दुःखिता वरवर्णिनी बालकाञ्क्षुदया आक्रान्तान् रुदतः पश्यति भृशं याचमानांश निवारान् कष्टम् आप पतिव्रता चिन्तयामास दुःखार्ता तोकान् वीक्ष्य क्षुधातुरान् नृपः न अस्ति पुरे हि अद्य खं याचे वा करोमि किं न मे त्राता अस्ति पुत्राणां पतिः मे नास्ति सन्निधौ रुदन्ति बालकाः कामं धिङ्मे जीवनम् अद्य वै धनहीनां च मां त्यक्त्वा तपः तप्तुं गतपतिः न जानाति समर्थो अपि दुःखितां धनवर्जितां बालानां भरणं केन करोमि पतिना विना मरिष्यन्ति सुताः सर्वे क्षुधया पीडिता वृषम् एकं सुतं तु विक्रीय द्रव्येण कियता पुनः पालयामि सुतान् अन्यान् एष मे विहितः विधिः सर्वेषां मारणं न अद्धा युक्तं मम विपर्यये कालस्य कलनाय अहं
विक्रीणामि तथा आत्मजं हृदयं कठिनं कृत्वा सञ्चिन्त्य मनसा सती सा दर्भरज्ज्वा बद्ध्वा अथ गले पुत्रं विनिर्गता मुनिपत्नी गले बद्ध्वा मध्यमं पुत्रम् औरसं शेषस्य भरणार्थाय गृहीत्वा चलिता गृहान् दृष्टा सत्यव्रतेन आर्ता तापसी शोकसंयुता पप्रच्छ नृपतिः तां तु किं चिकीर्षसि शोभने रुदन्तं बालकं कण्ठे बद्ध्वा नयसि का अधुना किमर्थं चारु सर्वाङ्गी सत्यं ब्रूहि मम अग्रतः ऋषिपत्निरुवाच विश्वामित्रस्य भार्या अहं पुत्रो अयं मे नृपात्मज विक्रेतुम् औरसं कामं गमिष्ये विषमे सुतम् अन्नं नास्ति पतिः मुक्त्वा गतः तप्तुं नृप क्वचित् विक्रीणामि क्षुधार्ता येनं शेषस्य भरणाय वै राजोवाच पतिव्रते रक्ष पुत्रं दास्यामि भरणं तव तावदेव पतिः ते अत्र वनाच्चैव आगमिष्यति वृक्षे तव आश्रम अभ्यासे भक्ष्यं किञ्चित् निरन्तरं बन्धयित्वा गमिष्यामि सत्यमेतद्ब्रवीमि अहम् इत्युक्ता सा तदा तेन राज्ञा कौशिककामिनी बिबन्धं तनयं कृत्वा जगाम आश्रममण्डलं सः अभवद्गालवः नाम गलबन्धात् महातपाः सा तु स्वस्य आश्रमे गत्वा मुमोद बालकैः वृता सत्यव्रतस्तु भक्त्या च कृपया च परिप्लुतः विश्वामित्रस्य च मुनेः कलत्रं तद्बभारः वने स्थितान् मृगान् हत्वा वराहान् महिषान् तथा विश्वामित्र वन अभ्यासे मांसं वृक्षे भवन्दः ऋषिपत्नी गृहीत्वा तत् मांसं पुत्रान् अदात् ततः निर्वृत्तिं परमां प्राप्य भक्ष्यम् अनुत्तमम् अयोध्यां चैव राज्यं च तथैव अन्तःपुरं मुनिः गते तप्तुं नृपेण तस्मिन् वसिष्ठः पर्यरक्षत सत्यव्रतो अपि धर्मात्मा हि अतिष्ठन् नगराद् बहिः पितुराज्ञां सम् आस्थाय पशुघ्नव्रतवान् वने सत्यव्रतः हि अकस्माच्च कस्यचित् कारणात् नृपः वसिष्ठे च अधिकं मन्युं धारयामास नित्यदा त्यज्यमानं वने पित्रा धर्मिष्ठं च प्रियं सुतं न वारयामास मुनिः वसिष्ठः कारणेन पाणिग्रहणमन्त्राणां निष्ठा स्यात् सप्तमे पदे जानन्नपि स धर्मात्मा विप्रदार परिग्रहे कस्मिंश्चित् दिवसे अरण्ये मृग अभावे महीपतिः वसिष्ठस्य च गान्धोग्ध्रीम् अपश्यत् वनं मध्यगां तां जगान क्षुधार्तः तु क्रोधात् मोहात् च दस्युवत् वृक्षे बबन्ध तन्मांसं नीत्वा स्वयम् अभक्षयत् ऋषिपत्नी सुतान् सर्वान् भोजयामास तत्तदा शङ्कमाना मृगस्य इति न गोः इति च सुव्रता वसिष्ठः तु हतान्धोग्ध्रीं ज्ञात्वा क्रुद्धः तमब्रवीत् दुरात्मन् किं कृतं पापं धेनुगातात् पिशाचवत् एवं ते शङ्कवः क्रूराः पतन्तु त्वरिताः त्रयः गोवधात् दारहरणात् पितुः क्रोधात् तथा वृषं त्रिशङ्कुः इति नाम्ना वै भुवि ख्यातः भविष्यसि पिशाचरूपम् आत्मानं दर्शयन् सर्वदेहिनां व्यास उवाच एवं शप्तः वसिष्ठेन तदा सत्यव्रतः नृपः चचार च तपत्तीव्रं तस्मिन् एव आश्रमे स्थितः कस्माच्चित् मुनिपुत्राः तु प्राप्य मन्त्रम् अनुत्तमं ध्यायन् भगवतीं देवीं प्रकृतिं परमां शिवाम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां सप्तमस्कन्धे सत्यव्रत आख्यानवर्णनं नाम दशमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।